जयते विजयते जयत इति जयते निष्पाजुरसि सर्वाजुरसि सर्वमाजुरसि यतो वातो मनो जवाः यतः क्षरन्ति सिन्धवः तासां ता सर्वासा गुमृचा अभिषिञ्चामि वर्चसा समुद्र इवासि गम्भरा सोम इवास्यदाभ्यः अग्निरिव विश्वतः प्रत्यङ् सूर्य इव ज्योतिषा विभोः अपायो द्रवणे रसः तमः वस्मा आमुष्याय डाय तेजसे ब्रह्मवर्चसाय गृह्णामि अपाय ऊर्मौरसः तमः वस्मा आमुष्याय डाय ओजसे वीर्याय गृह्णामि अपायो मध्यतो रसः तमः वस्मा आमुष्याय डाय पुष्ट्यै प्रजननाय गृह्णामि अपायो यज्ञियो रसः तमः वस्मा आमुष्याय डाय आयुषे दीर्घायुत्वाय गृह्णामि वृषशैलाधिप एव दैव तन्नः वृषभाद्रीश्वर एव दैव तन्नः फडिशैलाधिप एव दैव तन्नः भगवान् वेङ्कट एव दैव तन्नः श्रीश्रीनिवासः परदैव तन्नः श्रीश्रीनिवासः परमन्धनन्दः श्रीश्रीनिवासः कुलदैव तन्नः श्रीश्रीनिवासः परमागतिर्नः वत्राब्जे भाग्यलक्ष्मेः करतनगमने सर्वदा दानलक्ष्मेः दोर्दण्डे वीरलक्ष्मेः हृदय सरसिजे भूतकारुण्यलक्ष्मेः खड्गाग्रे शौर्यलक्ष्मेः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मेः सर्वाङ्गे सौम्यलक्ष्मेः मजितु विजयताम् सर्वसाम्राज्यलक्ष्मेः श्रीर्वर्चस्वमाच्यमारोग्यमाविधा शोभामानम् महीयते धान्यम् धनम् पशुम् बहुपुत्रलाभम् शतसंवत्सरम् दीर्घमायुः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मीप्रसन्नवेङ्कटेश्वरप्रसादसिद्धिरस्तु।